अभिप्रेहि दक्षिणतो भवा मेधा वृत्राणि जङ्घना बभूरि जिरे धरणम् मध्व अग्रमुभावंशु प्रधामि त्वया मन्यो सरधमा रुजन्तो अर्षमाना मरुत्वः

दा जा जा दे रा देवो राजुण ध्रुवन्ो बृहस्पति ध्रुवंधईन्द्रश्चाश्च राधारय ध्रुव ध्रुवं ध्रुवेण हिषा तस्म देवादिब्रवन्न अयंज ब्रह्मणस्पति पर्वत जीवा इन्द्रजिभे ह्रुवस्तिष्ठा इह राष्ट्रमुदारय अभिदिष्ट पृदन्यतः अदरे सन्तुष त्रवः इन्द्रजिवौ वृत्रः तिष्ठ अपः क्षेत्राणि सञ्जयन् इन्द्रजेण मदीधरतु तद्वयन्तीम् पत्नी श्रियौ चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके वजुष्टामुदारा ताम् पत्मिनीम् शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तान् तामृणे आदित्य बर्नेत भसोधिजा तो वनस्पतिस्तव वृक्षोद बिल्वः तस्य फलानि न बदार बंदुमाजा तराजा स्यवाच्य अलक्ष्वी उपाय तुम्हां देश रस के कीर्तिस्य बने नादा प्रादर्भो दोस्त राष्ट्र स्विन कीर्तिवृत्तिमदा दुमे छुट्टी ृथ धर्वाधद्वारा दुरा निषा इंदमूरी तारक राव ट्रस्ट भवन शंकुस्थापन महोत्सव सुभ कर्मणि संभव मंत्र लोपे तंत्र लोपे क्रियालोपे भक्ति लोपे शक्ति लोपे नम् भवति सदाय पुरुषस्य तेन्द्रियाय शिवेन्द्रिये प्रतिष्ठति एकान्ताय कल्याण निर्धरे निर्धरेऽधिराम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् शुभगुम् शुभौ